स्वरूपाषाढ्याय नमः, क्रोधागाराकुशजलाय नमः, मनोरोगशोदण्डाय नमः, पंचधर्मानुधायकाय नमः, गजारुणप्रभापूरमज्जरूपाणुपुराय नमः, चंपकाशोकपट्टाग सौगन्धनशजाय नमः, कुरुबन्धमणिश्रेणीकृतकोटिमण्डिताय नमः, अष्टमी चन्द्रप्रभायाधरिकस्तरशोभिताय नमः, मुखचन्द्रघण्टामृगाभिषेकाय नमः, मदनशमनमहाकल्यागहरतोरणजनिताय नमः, भक्तलक्ष्मीपरिवाह चतुर्वीणावलोचनाय नमः, नमचम्पकविश्वामानाथाय नमः, ताराकान्तिरत्नाय नमः, कदम भवदेकप्तकर्णपुरमनोराय नमः, ताटङ्गिरिभूतादपुरोरपटदाय नमः, पद्मरागसरादशपरिभावैगोर्भवे नमः, नवविद्रमश्येनकालेशदाय नमः, शुद्धविद्याङ्कराकरादशभूतदशुधाय नमः, कर्पूरवेणिकमदासमाकर्षीरेन्द्राय नमः, नजसल्लाभमादर्यविनर्भरसद्गच्छप्ते नमः नमः, नेत्रगोपरक्षितस्मृतमाभिज्ञाय नमः, गुरुगृहाय नमः, कूर्मवेष्टप्रदाय नमः, नखदेरिसज्जननवजनपूर्णाय नमः, पदद्वयप्रभाजालापराक्रस्वरूपाय नमः, सञ्जानमणिमन्दिरामण्डलश्रीपदाय नमः, मरानिमण्डलगमनाय नमः, महाधामशेवने नमः, सर्वारुणाय नमः, प्रपत्याङ्गाय नमः, सर्वाभरणभूषणाय नमः, शिवकामेश्वराङ्गस्थाय नमः, शिवाय नमः, स्वामिनमलवाय नमः, शिवेरमदसङ्गस्थाय नमः, श्रीमण्डलनायकाय नमः, चिन्तामणिराजस्थाय नमः, पञ्चब्रह्मासनस्थाय नमः, महापरमानिषदाय नमः, कदम्बवासिन्ये नमः, सदासागरमध्यस्थाय नमः, कामाक्षे नमः, कामदायिने नमः, देवरसिकरसङ्गातस्तूयमानालोभाय नमः, भण्डासुरपदलोकशक्तिसेनासमन्विताय नमः, सम्पदगणेशमारूढा सिन्धूरपरिसेविताय नमः, अश्वारूढाधिष्ठितासवकोटिकोटिभरावताय नमः, चक्रराजधारूढा सर्वायुधपुरस्कृताय नमः, गेयचक्रधारूढामण्डलपरिसेविताय नमः, त्रिचक्रधारूढादण्डनादाप्रस्थिताय नमः, ज्वालामालिकाक्षप्तवह्निभ्रागरवदिकाय नमः, भण्डशनिविरुद्धशक्तिभक्तमहर्षिणाय नमः, नित्यापराक्रमार्णवादरक्षणसमस्ताय नमः, भण्डपुत्रप्रदत्तबालाभद्रं नन्दिताय नमः, मङ्गणीयम्बाभिजिताभिषङ्गवदोषिताय नमः, विश्वप्रज्ञानहरणवाराहि वीरनिताय नमः, कामेश्वरं कालोकाकलपदश्रीगणेश्वराय नमः।